श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। अभिषेकोत्सवात् तस्मात् यस्या निर्यातनोत्सवः अत्यरिच्यततां वन्दे भव्यां भरतदेवताम्। अभिषेकोत्सवात् तस्मात् यस्या निर्यातनोत्सवः अत्यरिच्यततां वन्दे भव्यां भरतदेवताम्। उपास्य वर्षाणि 14 त्वाम् उत्तारिकाम् उत्तरकोसलस्थाः सनन्दनाद्यैरपि दुर्विगाहम् सान्तानिकं लोकमवापुरग्र्यम्। पादावनि प्रत्ययितो हनूमान् सीतामिव त्वां चिरविप्रयुक्तां प्रणम्य पौलस्त्य रिपोरुदन्तम् विज्ञापयामास विनीतवेषः। तवाभिषेकान् मणिपादरक्षे मूले निषेकादिव वृद्धियोग्यात् जहुस्तदैव त्रिदशाङ्गनानां प्रम्लानतां पत्रलताङ्कुराणि। सर्वतस्त्वदभिषेकवासरे सम्यगुद्धृतसमस्तकण्टके राघवस्य विपिनेषु पादुके यत्र कामगमता व्यवस्थिता किं 14 वत्सरैः नित्यमेव मणिपादुके युवां पादयोस्त्रिभुवनाधिराजयोः यौवराज्यमधिगच्छतं स्वयं रामस्य राक्षसवधत्वरितस्य काले पादावनि प्रकटयन्निव पार्ष्णिगुप्तिम् आचित्रकूटमधिगम्य शशंस वार्ताम् अव्याहतत्वदभिषेकमृदङ्गनादः भद्राणि देवि जगतां प्रतिपादयिष्यन् प्रागेव येन भवतीं भरतोऽभ्यषिञ्चत्। मन्ये कपीश्वर विभीषणयोर्यथावत् सन्तन्यते स्म तत एव किलाभिषेकः। संभिद्यमानतमसा सरयूपनीतैः संवर्धितस्तव शुभैरभिषेकतो यैः मन्ये बभूव जलधिर्मणिपादरक्षे रामास्त्रपावकशिखाभिरशोषणीयः। पादावनि त्वदभिषेचनमङ्गलार्थं बेरीशतं भृशमताड्यत यत्प्रतीतैः आकर्ण्य तस्य सहसा तुमुलं निनादं लङ्काकवाटनयनानि निमीलितानि। तापोद्गमस्त्वदभिषेकजलप्रवाहैः उत्सारितस्त्वरितमुत्तरकोसलेभ्यः लेभे चिराय रघुपुङ्गवपादरक्षे लङ्कावरोधसुदृशां हृदयेषु वासम् आवर्जितं विधिविदा मणिपादरक्षे पद्मासनप्रियसुतेन पुरोहितेन आसीन्निदानमभिषेकजलं त्वदीयं नक्तञ्चरप्रणयिनी नयनोदकानां देवि त्वया स्नपनसम्पदि संश्रितायां दग्धे पुरे दशमुखस्य वलीमुखेन आसीत्ततः प्रभृति विश्वजनप्रतीतम् अद्योग्निरित्यविततं वचनं मुनीनाम् आयोध्यकैस्त्वदभिषेकसमिद्धहर्षैः आत्मा पिता श्रुतिसुखं ननुते तदानीं रामस्य राक्षसशिरो लवनेऽप्यशाम्यन् येषां ध्वनिर्विजयशङ्खरवो बभूव। प्रथयितुमभिषेकं पादुके तावकीनं दुरितशमनदक्षे दुन्दुभौत्ताड्यमाने सपदि परिगृहीतं साध्वसं देवि नूनं दशवदनवधूनां दक्षिणैर्नेत्रकोशैः रघुपतिपदरक्षे रत्नपीठे यदा त्वाम् अखिलभुवनमान्याम् अभ्यषिञ्चद्वसिष्ठः दशमुखमहिषीभिर्देवि बाष्पायिताभिः स्तनयुगमभिषेक्तुं तत्क्षणादन्वमंस्थाः रामास्त्राणि निमित्तमात्रमिह ते लब्धाभिषेका स्वयं रक्षस्तक्षपयाञ्चकार भवति भद्रासनस्थायिनी
यद्दोष्णामतिवेलदर्पदवतुज्ज्वालोष्मलानां तदा निष्पिष्टैकलधौतशैलशिखरैः कर्पूरचूर्णायितं श्रुत्वैवं हनुमन्मुखाद्रघुपतेः प्रत्यागतिं तत्क्षणात् आसीदद्भरतानुवर्तनवशादारूढकुम्भस्थलाम् कालोन्निद्रकदुष्णदानमधिरामाद्यद्विरे पध्वनि श्लाघाचाटुभिरस्तु तेव भवतीं शत्रुञ्जयः कुञ्जरः प्रत्यागतस्य भवतीमवलोक्य भर्तुः पादारविन्दसविधे भरतोपनीतां पूर्वाभिषेकविभवाभ्युचितां सपर्यां मध्ये सतामकृतमैथिलराजकन्या सम्प्रेक्ष्य मैथिलसुता मणिपादरक्षे प्रत्युद्गतस्य भवतीं भरतस्य मौलौ निर्दिश्य सा निभृतमञ्जलिना पुरस्तात् तारादिकाः प्रियसखीरशिषत्प्रणन्तुं तुल्येऽपि देवि रघुवीरपदाश्रयत्वे पूर्वाभिषेकमधिगम्य गरीयसी त्वं तेनैव खल्व भजतां मणिपादरक्षे रक्षः प्लवङ्गमपति भवतीं स्वमूर्ध्ना निर्वृत्तराक्षसचमू मृगया विहारो रङ्गेश्वरः स खलु राघववंशगोप्ता वंशक्रमादुपनतं पदमाददानो मान्यं पुनस्त्वयि पदं निदधे स्वकीयं तत्तादृशोश्चरणयोः प्रणिपत्य भर्तुः पौरास्त्वया विधृतयोः प्रतिपन्नसत्त्वाः प्राप्ताभिषेकविभवामपि पादुके त्वामानन्दबाष्पसलिलैः पुनरभ्यषिञ्चन् मातस्त्वयैव समये विषमेऽपि सम्यक् राजन्वतीं वसुमतीमवलोक्य रामः सञ्जीवनाय भरतस्य समग्रभक्तेः सत्यप्रतिश्रवतयैव चकार राज्यम् पादावनिप्रतिगतस्य पुरीमयोध्यां पौलस्त्यहन्तुरभिषेकजलार्द्रमूर्तेः अंसे यथार्थमधिवास्य निजैर्यशोभिः कस्तूरिकेव निहिता वसुधा त्वयैव यासौ चतुर्दश समाः पतिविप्रयुक्ता विश्वम्भरा भगवती विधृता भवत्या विन्यस्यतां रघुपतेर्भुजशैलशृङ्गे भूयोऽपि तेन सहितां भवती बभार निस्तीर्णदुःखजलधेरनघस्य देवी त्वत्सम्प्रयुक्तरघुनाथपदान्वयेन सद्यः सनन्दनमुखैरपि दुर्निरीक्षा साम्राज्यसम्पदपरा भरतस्य जज्ञे निर्गत्य देवि भरताञ्जलिपद्ममध्यात् भूयः समागतवती पुरुषोत्तमेन पद्मेव भद्रमखिलं मणिपादरक्षे प्रादुश्चकार भवती जगतान्त्रयाणां रघुपतिमधिरोप्य स्वोचिते रत्नपीठे प्रगुणमभजथास्त्वं पादुके पादपीठं तदपि बहुमतिस्ते तादृशी नित्यमासीत् क्व नु खलु महितानां कल्प्यते तारतम्यम् अनुवृत्तरामभावः शङ्के निर्विष्टचक्रवर्तिपदाम् अधुनापि रङ्गनाथः सचमत्कारं पदेन भजति त्वाम् अनुवृत्तरामभावः शङ्के निर्विष्टचक्रवर्तिपदाम् अधुनापि रङ्गनाथः सचमत्कारं पदेन भजति त्वाम् इति श्रीकवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे निर्यातना पद्धतिः अष्टमी। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। अस्मद्गुरुभ्यो नमः।